विघ्नते च नमः खिलते च प्रखिलते च नमो भक्तिकेभ्यो देवानागुं हृदयेभ्यो नमो भिक्षीणकेभ्यो नमो विचिन्वद्भ्यो नमः निर्हतेभ्यो नमः मीवद्भ्यः ग्रामे अन्नसस्पते दरिद्रह्णीनलोहिता येषाम् पुरुषाणाम् येषाम् पशूनाम् माभेर्मारोमो येषाम् किञ्चनाममत या ते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृतजीवसे इमागुम् रुद्राय तवसे कपर्दिने शयद्वीराय प्रवरामहे पतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्पम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो वयस्कृतिः शयद्वीराय नमसा विधेमते यक्षम् च यो